कल्याण जगन्नाथ। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। पंचदशोऽध्यायः श्रीपुरुषोत्तमयोगः श्रीभगवानुवाच अर्धमूलमनस्साखमस्तसम्प्रावृत्तयम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अगाश्च ऊर्ध्वं प्रसुताश्च साखाः अगाश्च मूलानि कर्मानुबन्धेन मनुष्य लोके कर्मस्ते हतथोपलभ्यते नन्तो न जानीमन्तो प्रतिष्ठा असुवर्धनेन सवेदोनमूलावसङ्गसस्तेन विवेचित्वा कथं पदं तत्परिभाविताभ्यस्मिन् तानानि वर्तन्ते भूयः अनेन जातिं संप्रवृत्ते पशुतापर तद्धामं कर्मं अवैवांशो जीवलोके जीवभूता सनातनः। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। ग्रामं तत्नं भावि पंजाबं काग्रान्वितं विभ्राणान् पश्यन्ति चन्द्रामचिरच्चाग्नो तस्मै च विद्धिमामगं रामाविश्वच भूतानि कारयामोयसा नामीतो सति सर्वा शिवमनुत्तरमा प्राणिरङ्गमस्तः प्राणपानस्वाहा सर्वदेतोऽहमखिलादुचित्तमा तस्मै पुरुषोत्तम योगमेव संगोणो जानाति।